जायत ततो रात्र्याजायत ततः समुद्रो अर्णवः संवत्सरो अजायत रात्राणि विश्वस्य समुद्रादर्णवादसे संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिथुनो वशी यथा पूर्वमगल्पये दिवं च सूर्याचन्द्रमसो भासायसा पूर्वमकल्पयते दिवं च पृथिवीं चान्तरिक्षमतो स्वाहा सूर्याचन्द्रमसो धातायथा पूर्वमकल्पयते दिवं च पृथिवीं चान्तरिक्षमतो स्वाहा नारुदायेषु शत्रावः पराजितासो अपनिलायन्ता संश्रेष्ठं धनामुभयं समाग्रेतमस्तभ्यं दत्तां रोणश्च मन्युः प्रियं दधानागृतायेषु शत्राः पराजितासो अपनिलायन्ताम्